सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। अथ श्रीमद्भागवत माहात्म्य अथ चतुर्थोऽध्याय। सूत उवाच। अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्याम पीतवासा मनोहरः काञ्चीकलापरुचिरो लसन्मुकुटकुण्डलः त्रिभङ्गललितश्चारु कौस्तुभेन विराजितः कोटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिर्मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादय तत्कथाश्रवणार्थं ते गूढरूपेण संस्थिताः। तदा जय जयारावो रसपुष्टिरलौकिकी चूर्णप्रसूनवृष्टिश्च मुहुशङ्खरवोऽप्यभूत्। तत्सभासमसंस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत्। अलौकिकोऽयं महिमा मुनीश्वरा सप्ताहजन्योऽद्य विलोकितो मया मूढा शठाये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो नृलोके ननु नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम् अघोघविध्वंसकरं तथैव कथा समानं भुवि नास्ति चान्यत्। के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः। कुमारा ऊचुः। ये मानवाः पापकृतास्तु सर्वदा सदा दुराचाररता विमार्गगाः क्रोधाग्निदग्धा कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीना पितृमातृदूषकास्तृष्णाकुलाश्च श्रमधर्मवर्जिता ये दाम्भिकामत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्चोग्रपापाछलछद्मकारिणः क्रूरा पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति शठाहठेन ये परस्वपुष्टा मलिना दुराशयाः सप्ताहयज्ञेन कलौ पुनन्ति ते सप्ताहयज्ञेन कलौ पुनन्ति ते। अत्र ते कीर्तयिष्याम इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानि प्रजायते। तुङ्गभद्रातटे पूर्वम् अभूत्पत्तनमुत्तमं यत्र वर्णासुधर्मेण सत्कर्म तत्पराः। आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः स्रोतस्मार्तेषु निष्णातो द्वितीय इव भास्कर। भिक्षुको वित्तवान् लोके तत्प्रिया धुन्धुली स्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी शुक्लोद्भवा। लोकवार्तारतः क्रूरा प्रायशो बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलहप्रिया। एवं निवसतो प्रेम्णा दम्पत्योरमाणयोः। अर्था कामस्तयोरासन्न सुखाय गृहादिकं। पश्चाद्धर्मः समारब्धास्ताभ्यां सन्तानहेतवे गोभूहिरण्यवासांसि दिनेभ्यो यच्छत सदा। धनार्धं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम्। एकदा स द्विजो दुःखादगृहं त्यक्त्वा वनं गतः। मध्याह्ने तृषितो जातस्तडागं समुपेयिवान्। पीत्वा जलं निषण्णस्तु प्रजादुःखेन कर्षितः। मुहूर्तादविसत्तत्रैव सन्न्यासी कश्चिदागतः। दृष्ट्वा पीतजलं तं तु विप्रो यातस्तदन्तिकं नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरा। यतिरुवाच कथं रोदिषि विप्रत्वं का ते चिन्ता बलीयसी। वद त्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणं। ब्राह्मण उवाच किं ब्रवीमि ऋषे दुःखं पूर्वपापेन सञ्चितं। मदीया पूर्वजास्तोऽयं कवोष्णमुपभुञ्जते। मद्दत्तं नैव गृह्णन्ति प्रीत्या देवास्तु जातयः। प्रजादुःखेन शून्योऽहं प्राणास्त्यक्तुमिहागतः। धिग्जीवितं प्रजाहीनं धिग्ग्रहं च प्रजां विना। धिग्धनं चानुपत्यस्य धिक्कुलं सन्तति विना। पाल्यते या मया धेनु सा वन्ध्या सर्वथा भवेत्। यो मया रोपितो वृक्षः सोऽपि वन्ध्यत्वमाश्रयेत्। यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति। निर्भाग्यस्यानपत्यस्य किमतो जीवितेन मे। इत्युक्त्वा स रुरोदोच्चैस्तत्पार्श्वं दुःखपीडितः। तदा तस्य तेश्चित्ते करुणा भूद्गरीयसी। तद्भालाक्षरमालां च वासयामास योगवान्। सर्वं ज्ञात्वा यति पश्चाद्विप्रमुचे सविस्तरं। यतिरुवाच मुञ्चाज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः। विवेकं तु समासाद्य त्यज संसारवासनां। शृणु विप्रमया तेद्य प्रारब्धं तु विलोकितं। सप्तजन्मावधि तव पुत्रो नैव च नैव च। सन्तते सगरो दुःखमवापाङ्गः पुरा तथा। रेमुञ्चाद्य कुटुम्बाशां सन्न्यासे सर्वथा मुखं। ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि। नो चेत्यजाम्यहं प्राणास्त्यग्रे शोकमूर्छितः। पुत्रादिसुखहीनोऽयं सन्न्यासः शुष्क एव हि। गृहस्थः सरसो लोके पुत्रपौत्रसमन्वितः। इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः। चित्रकेतुर्गतः कष्टं विधिलेखविमार्जनात्। न यास्यसि सुखं पुत्राद्यथा देव हतोद्यमः। अतो हठेन युक्तोऽसि ह्यर्थिनं किं वदाम्यहम्। तस्याग्रहं समालोक्य फलमेकं स दत्तवान्। इदं भक्ष्य पत्न्या त्वं तदा पुत्रो भविष्यति। सत्यं शौचं दयादानम् एकभक्तं तु भोजनं। वर्षावधि स्त्रिया कार्यं तेन पुत्रोऽति निर्मलः। एमुक्त्वा ययौ योगी विप्रस्तु गृहमागतः। पत्न्या पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित्। तरुणी कुटिला तस्य सख्यग्रे च रुरोधः। अहो चिन्तामोत्पन्ना फलं चाहं न भक्षये। फलभक्षेण गर्भस्याद्गर्भेणोदर्वृद्धिदा। स्वल्पभक्षं ततो शक्ते गृहकार्यं कथं भवेत्। दैवाद्घाटी व्रजेद्ग्रामे पलायेद्गर्भिणी कथं। शुकवन्निवसेद्गर्भस्थं कुक्षे कथमुत्सृजेत्। तिर्यक्चेदागतो गर्भस्तदा मे मरणं भवेत्। प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे। मन्दायां मयि सर्वस्वं न नान्दा संहरेत्तदा। सत्यशौचादिनियमो दुराराध्यः स दृश्यते। लालने पालने दुःखं प्रसूता याश्च वर्तते। वन्ध्या वा विधवा नारी सुखिनी चेति मे मति। एवं कुतर्कयोगेन तत्फलं नैव भक्षितं। पत्या पृष्टं फलं भुक्तं भुक्तं चेति तरयितम्। एकदा भगिनी तस्यात्तद्गृहं स्वेच्छया गता। तदग्रे कथं सर्वं चिन्तेयं महती हि मे। दुर्बला तेन दुःखेन ह्यनुजैकरवाणिकीं। सा ब्रवीन् मम गर्भोऽस्ति तं दास्यामि प्रसूतितः। तावत्कालं स्वगर्भेव गुप्ता तिष्ठ गृहे सुखं। वित्तं त्वं मत्पतेर्यच्छ सते दास्यति बालकं। षाण्मासिको मृतो बाल इति लोको वदिष्यति। तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे। फलमर्पयधीन्वै त्वं परीक्षार्थं तु साम्प्रतं। तत्तदाचरितं सर्वं तथैव स्त्रीस्वभावतः। अथ कालेन सा नारी प्रसूता बालकं तदा। आनीय जनको बालं रहस्ये धुन्धुलीं ददौ। तया तया च कथितं भर्त्रे प्रसूता सुखमर्भग। लोकस्य सुखमुत्पन्नमात्मदेव प्रचोदयात्। ददौ दानं द्विजातिभ्यो जातकर्म विधाय च गीतवादित्रिघोपूतद्वारे मङ्गलं बहु। भर्तुरग्रे ब्रवीद्वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्ये निर्दुग्धा कथं पुष्णामि बालकं। मत्स्वसुश्च प्रसूतायां मृतो बालस्तु वर्तते तामाकारगृहे रक्ष सातेर्भं पोषयिष्यति। पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य धुन्धुकारीति नाममात्रा प्रतिष्ठितं। त्रिमासे निर्गते चाथ साधेनु सुसुवेर्भकं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमादधे मत्वाश्चर्यं जनाः सर्वे दिदृक्षार्थं समागताः। भाग्योदयोऽधुना जात आत्मदेवस्य पश्यत धेन्वा बालः प्रसूतस्तु देवरूपीति कौतुकं। न ज्ञातं तद्रहस्यं तु केनापि विधियोगतः। गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकरोत्। कियत्कालेन तौ जातौ तरुणौ तनयाबुभौ। गोकर्णः पण्डितो ज्ञानी धुन्धुकारी महाखल स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः दुष्परिग्रहकर्ता च शवहस्तेन भोजनं। चौरः सर्वजनेद्वेषी परवेश्मप्रदीपकः लालनायार्भकान् धृत्वा सद्यः कूपे न्यपातयत्। हिंसकः शस्त्रधारी च दीनान्धानं प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्तः स्वसङ्गतः। तेन वैश्याकुसङ्गेन पित्र्यं वित्तं तु नाशितम्। एकदा पितरौ ताड्य पात्राणि स्वयमाहरत्। तत्पिता कृपणः प्रोच्चैर्धनहीनो रुरोधः वन्ध्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः। क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत्। प्राणास्त्यजामि दुःखेन हा कष्टं मम संस्थितं। तदानीं तु समागत्य गोकर्णो ज्ञानसंयुधः बोधयामास जनकं वैराग्यं परिदर्शयन्। असारः खलु संसारो दुःखरूपी विमोहकः। सुता कस्य धनं कस्य स्नेहवाञ्ज्वलते निशं। न चेन्द्रस्य सुखं किञ्चिन्न सुखं चक्रवर्तिनः। सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः। मुञ्चाज्ञानं प्रजारूपं मोहतो नरके गति। निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज। तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत्। किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम्। अन्धकूपे स्नेहपासे बद्धः पङ्गुरहं षठः। कर्मणा पतितो नूनं मामुद्धर दयानिधि। गोकर्ण उवाच। देहे स्तिमांसरुधिरेऽभिमतिं त्यजत्वं जायासुतादिषु सदा ममतां विमुञ्च। पश्यानिशं जगदिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भव भक्तिनिष्ठः। धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णान्। अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा सेवाकथारसमहो नितरां पिबत्वम्। एवं सुतोक्ति वशतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गतषष्टिवर्ष। युक्तो हरेरनुदिनं परिचर्ययाशौ श्रीकृष्णमापनियतं दशमस्य पाठात्। श्रीकृष्णमापनियतं दशमस्य पाठात्।